इत्यादि दोषिनिबलन्तविद्या वृत्रस्तु उद्योग वृत्रस्तु अतिशीघ्र विभाग वृत्रस्तु व्यापार वृत्रस्तु नललक्ष्मीविभागराक्षाशीर्वाद अभिवृद्धिसिद्ध्यर्थस्यः सर्वरोगनिवारण अभिवृद्धिसिद्ध्यर्थस्यः ॐ धर्मार्थकाम्य मोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थस्य धर्मपत्न्याः पतिशुश्रूपप्रभगे दीर्घे सुमङ्गल्यसिद्ध्यर्थस्य मम कुटुम्ब मानव मानवी गानं सरस्वती दक्षिणामूर्ति ग्रीव प्रसादेन सकलविध विद्या पठन मनन लोकन पूर्ण अभ्यास सिद्ध्यर्थं वृक्षायं प्रथमजन्यायं सिद्ध्यर्थं सङ्गीत भरतनाट्य सकल शास्त्रकला स्पन्दन्तर अभिवृद्धि सिद्ध्यर्थम् अश्वन्ने मम गृहादि लक्ष्मी धान्य लक्ष्मी दीर्घ लक्ष्मी गज लक्ष्मी सन्तान लक्ष्मी विजयलक्ष्मी विद्यालक्ष्मी ऐश्वर्य धनलक्ष्मी इत्यादि अष्टलक्ष्मी निरन्तर निवास सिद्ध्यर्थ कल्पक विनायक महागणपति प्रसादेन सकलविध शङ्कर दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य वल्ली देवसेना समेत सुब्रह्मण्य स्वामी अनुभूति विभूति प्रसादेन कुटुम्ब शुभमङ्गल वैभव सिद्ध्यर्थं हरिहर पुत्र धर्म शास्त्र प्रसादेन कुटुम्ब क्षेमलाभ पुत्रलाभ सिद्ध्यर्थं पृथ्वी चित्र अलङ्कृत कामाक्षि कम्बरेश्वर क्षेत्र अलङ्कृत अखिलाण्डेश्वरी समेत जम्बुकेश्वर स्वाहा चित्र अलङ्कृत नृष्णाम्बिका समेत कलहस्तेश्वर स्वाग्नि चित्र अलङ्कृत विदुजाम्बा समेत अरुणाचलेश्वर स्वाहाय चित्र अलङ्कृत शिवगाम सुन्दरी समेत चिदम्बरराजेश्वर स्वाहा पञ्चभूत चित्र अलङ्कृत पार्वती परमेश्वर अनुग्रहेण आशीर्वादे अभिवृद्धि सिद्ध्यर्थ शिखजिह्म पूर्वजिह्म जिह्म जिह्मान्तरिषु बाल्यवैश्वकुमारी पर्वते स्वाभारस्य सम्भावित सकलविध पापदोष निवारण अभिवृद्धि सिद्ध्यर्थस्य अलमेल मङ्गः समेत वत्सवतार कुम्भवतार वामनावतार नृसिंहावतार कल्कीवतार श्रीराम अवतार श्रीकृष्ण अवतार परशुराम अवतार दशविध अवतार स्वरूप श्री वेङ्कटाचलपति प्रसादे रङ्गनाथेश्वर स्वामी कृपाकटाक्षर आशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य अणिमा सिद्धि लघिमा सिद्धि प्राप्ति सिद्धि प्रहगाम्य सिद्धि स्तव सिद्धि वशिस्तव सिद्धि अष्ट सिद्धि एव धाम अष्टविध ऐश्वर्य अभिवृद्धि सिद्ध्यर्थ वास्तु ब्रह्म वास्तु पुरुष प्रसादेन लोके नगरालयाश्रम सकल वास्तु दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य आदित्यादि नवग्रहे सकल विध नवग्रहे दोष निवारण उपद्रव निवारण सिद्ध्यर्थस्य श्रीमद् महाश्री भुविनाथेश्वर समेत सर्पकबलिदेवी कृपाकटाक्षर आशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य श्रीमद् महाश्री नवरात्रि दिन कनकदुर्गाम्बिक अनुग्रहेण आशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य ॐ देव्यै नमः सुन्दर्यै नमः गुणेश्वर्यै नमः एकसुन्दर्यै नमः महामन्त्राय नमः एकाङ्गराय नमः एकनायिन्यै नमः एकरूपिण्यै नमः महारूपिण्यै नमः शूलसूक्ष्मरूपिण्यै नमः मनोन्मन्यै नमः शङ्करामजनपक्षिण्यै नमः बिन्दुरूपिण्यै नमः पराशक्तिन्यै नमः योगिन्यै नमः पापनाशिन्यै नमः दयारूपिण्यै नमः वैष्णविन्यै नमः भक्तिघोराय नमः भक्तिप्रियन्यै नमः महाघोराय नमः शिवरूपिण्यै नमः विष्णुरूपिण्यै नमः सुष्मरूपिण्यै नमः पुरण्याय नमः पूर्णाय नमः पूर्णरूपिण्यै नमः पवित्राय नमः पद्मधारिण्यै नमः इन्द्राण्यै नमः ईशान्यै नमः पार्वतीन्यै नमः नारायण्यै नमः महालक्ष्मीन्यै नमः महादेवीन्यै नमः सुमङ्गलाय नमः नार्यै नमः वायुभेगिन्यै नमः महाज्ञान्यै नमः लिङ्गेश्वरिण्यै नमः परमेश्वरिण्यै नमः लोकेश्वरिण्यै नमः अघोरप्रतिन्यै नमः अधाय नमः अनन्तगोदरप्रियाय नमः प्रत्योज्ज्वलवासिन्यै नमः षोडशकालरूपिण्यै नमः त्रिष्ठाय नमः त्रिपुरसुन्दरिण्यै नमः पद्मरूपिण्यै नमः परमात्मिकाय नमः हरिवल्लभाय नमः पवस्पतिन्यै नमः अहनाय नमः अगासरूपिण्यै नमः नवर्गधारिण्यै नमः खड्गाङ्गधारिण्यै नमः कमलधारिण्यै नमः अनुधारिण्यै नमः चक्रधराय नमः गदाधराय नमः अनेकमूर्तप्रधाय नमः महारूपिण्यै नमः तपस्पतिन्यै नमः षोडशकालरूपिण्यै नमः कन्दाय नमः चामुण्डिकाय नमः चण्डिकाय नमः अम्बिकाय नमः सर्वेश्वरप्रतिन्यै नमः पशुप्रियन्यै नमः लोकरक्षप्रतिन्यै नमः लोकशोकविनाशकप्रतिन्यै नमः यशस्विन्यै नमः प्रियारूपिण्यै नमः श्रीमन्महाश्री कल्पकवल्लीदेवी नमो नमः। ॐ यो पुष्पं वेद कुसुमानुषमानुसुन्दरवाष्मम्। युष्मान् भवति। एवं वेद यो आयतनं वेद आयतनवान् भवति। वेदोत्तर मन्त्रपुष्पं सर्पे सत्रं सर्पे साम्न सर्पयामि आन्दोलकं दृश्यं नानाविध वेदोत्तर परिमल मन्त्रपुष्पं गुहर्पयामि। अधिदेवता प्रतिदेवता श्री गर्भगावती देवी नमो नमः। सर्वपुष्पं ज्योतिः।